लीलालब्धस्थापितलुब्धा किल लोकां लोकातीतैर्योगिभिरन्तश्चिरमृग्यां बालादित्यश्रेणिसमानद्युतिपुञ्जां गौरीमम्बामम्बुरुहाक्षीमहमीडे प्रत्याहारध्यानसमाधिस्थितिभाजां नित्यं चित्ते निर्वृतिकाष्ठां कलयन्तीं सत्यज्ञानानन्दमयीं तां तनुरूपां गौरीमम्बामम्बुरुहाक्षीमहमीडे चन्द्रापीडानन्दितमन्दस्मितवक्त्रां चन्द्रापीडालङ्कृतनीलालकभाराम् इन्द्रोपेन्द्राद्यर्चितपादाम्बुजयुग्मां गौरीमम्बामम्बुरुहाक्षीमहमीडे आदिक्षान्तमक्षरमूर्त्या विलसन्तीं भूते भूते भूतकदम्बप्रसवित्रीं सप्तब्रह्मानन्दमयीं तां तटिदाभां गौरीमम्बामम्बुरुहाक्षीमहमीडे मूलाधारादुत्थितवीथ्या विधिरन्ध्रं सौरं चान्द्रं व्याप्य विहारज्वलिताङ्गीं येयं सूक्ष्मा सूक्ष्मतनुस्थां सुखरूपां गौरीमम्बामम्बुरुहाक्षीमहमीडे नित्यः शुद्धो निष्कलयेको जगदीश साक्षी यस्या सर्गविधौ संहरणे च विश्वत्राणक्रीडनलोलां शिवपत्नीं गौरीमम्बामम्बुरुहाक्षीमहमीडे यस्या कुक्षौ लीनमखण्डं जगदण्डं भूयो भूयो प्रादुरभूदुत्थितमेव पत्या सार्धं ताम्रजटाद्रौ विहरन्तीं गौरीमम्बामम्बुरुहाक्षीमहमीडे यस्यामोतं प्रोतमशेषं मणिमाला सूत्रे यद्वत् कापि चरं चाप्यचरं च तामध्यात्मज्ञानपदव्यागमनीयां गौरीमम्बामम्बुरुहाक्षीमहमीडे नानाकार्यैः शक्तिकदम्बैर्भुवनानि व्याप्य स्वैरं क्रीडति येयं स्वयमेका कल्याणीं तां कल्पलतामानतिभाजां गौरीमम्बामम्बुरुहाक्षीमहमीडे आशापाशक्लेशविनाशं विदधानां पादाम्भोजध्यानपराणां पुरुषाणाम् ईशामीशार्धाङ्गहरं तामभिरामां गौरीमम्बामम्बुरुहाक्षीमहमीडे प्रातः काले भावविशुद्धः प्रणिधाना भक्त्या नित्यं जल्पति गौरी दशकं यः वाहं
भक्तिः सम्पदमग्र्यां शिवभक्तिं तस्यावश्यं पर्वतिपुत्री विदधाति तस्यावश्यं पर्वतपुत्री विदधाति इति श्रीमत्परमहंसपरिव्राजकाचार्यस्य श्रीगोविन्दभगवत्पूज्यपादशिष्यस्य श्रीमत्शङ्करभगवतः कृतौ गौरीदशकम्।